आरम्भं करोतु। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः महोदय। धन्यवादः महोदय। अस्तु, गतकक्षायां वयं रघुवंशात् द्वयानाम् अन्वयरचनां कृतवन्तः। किम् अभवत् कथायां? कुत्र वयं समापितवन्तः? सिंह दिलीपयोः सम्भाषणसमये हा, सिंहः अवदत् दिलीपं त्वं मूर्खः इति अहं मन्ये। यदा त्वं यौवनं प्रभुत्वं अपि च अल्पकारणेन त्यक्त्वा त्वं किं what साधयति? yeah, अल्पकारणं किं तत्र? धेनोः अम्, रक्षणार्थम्। अस्तु, तदनन्तरं दिलीपः किम् उक्तवान्? अम्, oh my goodness. सः उक्तवान् अहम् हा, अहं नन्दिन्याः अक्षिणे भीताः दृष्टवन्तः। सः किमपि न उक्तवान्, वक्तुम् उद्धृतवान्। उद्धृ आ, आ, नन्दिन्याः नेत्राक्षिणी दृष्ट्वा आ, तस्याः अक्षिणी किमर्थं नेत्रपूरितं भवति? नेत्रपूरितं सा भयभीता भयभीता सिंहस्य अस्ति। आक्रमणेन आ, सा भयभीता। आ, सः नन्दिन्यां दृष्ट्वा, नन्दिन्याः भीतिं दृष्ट्वा किमपि वक्तुम् उद्धृतवान्। अग्रे किं भवति इति इदानीं पश्यामः। अस्तु, गतकक्षायां रोहिणी महोदया कृतवती, राजश्री महोदया कृतवती। अद्य रुक्मिणी महोदय, भवती कर्तुम् इच्छति वा? प्रयत्नं करोमि महोदय। हा, सेयं स्वदेहार्पणनिष्क्रियेण निष्क्रयेण न्याय्या मया मोचयितुं भवतः न पारणा स्याद्विहता तवैवं भवेत् अलुप्तश्च मुनेः क्रियार्थः। उत्तमम्। एतत् द्वितीयं पदम् एकवारं पठतु। स्वदेहार्पणनिष्क्रयेण हा, एतत् पदं भवेत् अलुप्तश्च हा, भवेत् अलुप्तश्च। सम्पूर्णं पठतु।
सेयं स्वदेहार्पणनिष्क्रयेण न्याय्या मया मोचयितुं भवत्तः न पारणा स्याद्विहता तवैवं भवेदलुप्तश्च मुनेः क्रियार्थः। उत्तमम्। सेयं स्वदेहार्पणनिष्क्रयेण न्याय्या मया मोचयितुं भवत्तः न पारणा स्याद्विहता तवैवं भवेदलुप्तश्च मुनेः क्रियार्थः। दिलीपः तदनन्तरं किमुक्तवान्? अत्र एतत् पदं पश्यन्तु, एतत् भवतः नास्ति, भवत्तः। भवत्तः इत्युक्ते का विभक्त्यर्थः आगच्छति? पञ्चमी विभक्त्या पञ्चम्यर्थम् आगच्छति अत्र। त्वत् इति तस्य अर्थः। सिंहात्। दिलीपः वदति स्वदेहार्पण निष्क्रयेण। निष्क्रयम् इत्युक्ते निष्क्रयः इत्युक्ते क्रयम्। क्रयम् इत्यर्थे दत्तम् और सत्यं मूल्यं। मूल्यं निष्क्रयं क्रयम् इत्युक्ते मूल्यं। स्वदेहार्पण निष्क्रयेण इत्युक्ते मम देहम् अहं धेनोः देहार्थम् अहं ददामि। मम देहमेव क्रयमस्ति, मूल्यमस्ति। धेनोः रक्षणार्थम् अहं मम देहं मूल्यरूपेण समर्पयितुं इच्छामि। किमर्थं सः एवम् उक्तवान्? मम देहार्पणे निष्क्रयेण भवतः सिंहात् मोचयितुम् इत्युक्ते रक्षितुं, तत्र रक्षितुं। रक्षितुं। सेयम् इत्युक्ते सा इयं। सा इयं कस्य विषये अस्ति अत्र? नन्दिन्याः विषये। नन्दिन्याः विषये अस्ति। न्याय्या न्यायेन और अथवा नीति शास्त्रप्रकारम् इत्यहं मन्ये। अत्र किञ्चित् भिन्नमस्ति। अत्र अर्हा अस्ति। अर्हा तस्याः अर्हता अस्ति। नन्दिन्याः अर्हता अस्ति। नन्दिन्याः विशेषणं तत्पदम्। अहं मम देहं मूल्यरूपेण समर्पयामि। किमर्थं समर्पयामि? नन्दिनीं मोचयितुं। त्वत् नन्दिनीं मोचयितुम् अहं मम देहं मूल्यरूपेण समर्पयितुम् इच्छामि। सा मोचयितुम् अर्हा अस्ति। तस्याः अर्हता अस्ति विमोचनं प्राप्तुम्। पुनः किं वदति? पारणा इत्युक्ते पारणा इत्यर्थे पारणा मुनिः विहता धेनुः मुनिः पारणा न कृतवान्। चिन्ता नास्ति। कोऽपि जानाति वा पारणा इत्युक्ते किम् इति? When someone is hungry
And when they get a food, it's called parna. भोजनं Bhojanam. भोजनं एवं एकादश्यार्थं द्वादश्यां पारण Yeah, सत्यं Ekadashi. सत्यं सत्यं Ekadashi. Right. द्वादशी पारण सत्यं भोजनं उपवासानन्तरं भोजनं परन्तु साधारण अर्थः भोजनम् इत्यस्ति एवं करणेन नन्दिन्याः स्थले अहं मम शरीरं समर्पयामि मां खादतु एवं करणेन भवतः भोजनं ओ आगच्छति मुनेः क्रियार्थः अलुप्तः अलुप्तः इत्युक्ते लुप्तः Adrashya luptam means na drashyatam shakyate. Lupta means. तदेकम् अर्थमस्ति लोपं लोपः न भवति लुप्त ओ लोपः अलुप्तः न लोपः भङ्गः अपि भङ्गः न भवति मुनेः क्रियार्थः क्रियार्थः इत्युक्ते यज्ञादि विषया यज्ञादिक्रतु तस्य कृते धेनोः आवश्यकमस्ति यदि भवान् धेनुं मोचयति चेत् मुनेः होमक्रियार्थम् अपि किमपि लुप्तः न आगच्छति लोपः न आगच्छति नन्दिनी मुनेः गृहं गत्वा तस्य होमक्रिये साहाय्यं करोति एवं दिलीपः अवदत् अवगतं सामान्यार्थः आं महोदय तो स्याद् विहता पश्यामः पश्यामः ओके एकमेकं स्वीकृत्य पश्यामः सामान्यार्थः मम देहार्पणेन एषा धेनुः त्वत् विमोक्तुम् और विमुक्तिं प्राप्तुम् अर्हा अस्ति एवं करणेन भवतः भोजने नष्टं न आगच्छति च वसिष्ठस्य होमकार्ये बाधा अपि न भवति ओ ओके अवगतं या ओके सर्वेभ्यः अवगतं वा अस्तु प्रतिपदार्थं पदविच्छेदं करोतु सेयं सा इयं सन्धिः अपि वक्तुं वदतु चिन्ता नास्ति वदतु ओके सा इयं गुणसन्धिः तदनन्तरं अनुस्वारसन्धिः देन् निष्क्रयेण समस्तपदं परन्तु देहार्पण तत्र सवर्णदीर्घसन्धिः अस्ति अर्पण अनु नो अर्पण ओ नो देह अर्पण सवर्णदीर्घसन्धिः अस्ति समस्त देह अर्पण निष्क्रयेण सत्यं न्याय मया मोचयितुम् अनुस्वारसन्धिः भवतः न पारणा स्यात् विहता जस्त्वसन्धिः स्यात् विहता then तव एवं that is वृद्धि सन्धिः then अनुस्वार सन्धिः अत्र भवति then भवेत् अलुप्तश्च भवेत् भवेत् अलुप्तश्च जष्ट्व सन्धिः अलुप्तश्च अलुप्तः च श्चुत्वं भवति and then मुनेः क्रियार्थः उत्तमम् सा यं स्वदेह अर्पण निष्क्रयेण न्याय्या मया मोचयितुं भवतः न पारणा स्यात् विहता तव एवं भवेत्
अलुप्तः च मुनेः क्रियार्थः। अत्र यथा रुक्मिणीमहोदयया उक्तं सा इयं सेयं गुणसन्धिः स्वदेह अर्पण सवर्णदीर्घसन्धिः स्यात् विहता जष्ट्वं भवेतलुप्तः अत्रापि जष्ट्वमस्ति तवैवं वृद्धिसन्धिः अलुप्तश्च विसर्गस्य प्रथमं सकारादेशं भवति तदनन्तरं श्चुत्वं भवति। उत्तमम्। अत्र अनुस्वारत्रयमस्ति। प्रतिपदार्थं कुर्मः। सा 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 what should I say for सा यं धेनुः नन्दिनी प्रथमं तस्य व्याकरणांशं वदतु। व्याकरणं ओके तद् शब्दात् स्त्रीलिङ्गरूपं प्रथमा एकवचनं सा नन्दिनी धेनुः किमपि and then इयं इदं शब्दस्य मकारात् इदं शब्दस्य स्त्रीलिङ्गरूपं प्रथमा विभक्ति एकवचनं तदपि धेनुः नन्दिनी विषये एव। अत्र एकं पश्यन्तु सा इयम् इतः पूर्वम् अपि वयं दृष्टवन्तः। केवलं सा इति नन्दिन्याः विषये अस्ति, इयमपि नन्दिन्याः विषये अस्ति। कालिदासस्य एवम् उपयोगम् अस्ति सा इयं सः एषः अपि वयं दृष्टवन्तः। स्मरन्ति वा? स एषः अस्तु। स्वदेह अर्पणनिष्क्रयेण स्वदेह अर्पणनिष्क्रय शब्दः अकारान्त पुल्लिङ्गः तृतीया विभक्तिः एकवचनं तृतीया तेन निष्क्रयेण तृतीया एकवचनं निज कार निज देह निज देहं मूल्यं इव अर्पणहेतुना। अस्तु उत्तमं। न उत्तमम्। अत्र निष्क्रयः इत्युक्ते मूल्यम् अथवा क्रयः। तस्य अन्यम् अर्थम् अपि अस्ति प्रत्युपकारः इति। अस्मिन् सन्दर्भे मूल्यम् अथवा क्रयः इत्यस्ति। अत्र निस् अथवा नि इति उपसर्गः क्री धातु क्री क्रयणे अस्ति किल। क्रीणामि नवमगणधातुः इत्यादि। स्वस्य शरीरसमर्पणरूपेण मूल्येन इति मया लिखितमस्ति। चिन्ता नास्ति, भवती यदुक्तं तदपि साधु एव। न्याय्या आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं न्याय्या शब्दः अर्थः अर्हा आकारान्त स्त्रीलिङ्ग न्याय्या शब्दस्य प्रथमा एकविभक्ति रूपम् एकवचनरूपम् उचिता युक्ता अर्हा। मया अस्मद् शब्दः तदपि एकवचन तृतीया विभक्ति एकवचनं दिलीपस्य विषये दिलीपेन नत्वं नास्ति तत्र। अस्तु
क्षम्यतां मोचयितुं अव्ययं मुच् धातुः actually निच् प्रयोगः तुमुनन्तः उत्तमम् and then अर्थः कः अतः रक्षयितुं उत्तमम् मुच् धातोः निजन्तरूपमस्ति तस्य तुमुनन्तम् अव्ययं रूपमस्ति मोचयितुं रक्षितुं विमोक्तुं अत्र कथं जानीमः निच् अस्ति इति अथवा निच् निजस्य उपयोगं करणेन तस्य अर्थे किं परिवर्तनम् आगच्छति अय इति निच् प्रयोगस्य रूपं तत्र यकारः भवति यदि निजन्तं नास्ति चेत् तस्य अर्थं किं भवेत् तस्य कर्ता एव कार्यं करोति स्वस्य रक्षणं yeah. स्वस्य मोचनम् अत्र मोचयितुं कस्य रक्षणार्थं धेनोः रक्षणार्थम् उत्तमं भवतः भवत् शब्दः पञ्चमी विभक्ति एकवचनं भवत् शब्दः सिंहात् इत्यर्थः अत्र किञ्चित् भिन्नमस्ति अव्ययमस्ति तकारान्तप्रयोजनेन नगरात् नगरात् इति पञ्चमी विभक्तिरूपं परन्तु नगरतः इति अव्ययमस्ति एवमेव भवतः यदि पञ्चमी विभक्तिरूपम् उपयोक्तुम् इच्छामः चेत् किं भवति पदम् भवतः भवतः कुत्र भवतः इति कालिदासेन उक्तं कुत्र वा नाट् कुत्र कस्मात् कारणात् प्रायः छन्दस्य कारणात् सर्वेभ्यः अवगतं वा एतत् पदस्य अर्थम् not very clear नगरं पदमस्ति पञ्चमे विभक्तिरूपं किं भवति नगरात् अस्ति परन्तु अन्यं रूपम् अपि अस्ति किल नगरतः रामतः सीतातः सो एवमेव अत्रापि भवतः भवतः यद्यपि वयं तः इति रूपम् उपयुज्यामः नगरतः रामतः सीतातः तत्पदम् अव्ययं भवति एवमेव अत्रापि भवतः भवतः अव्ययमस्ति फ्राम् यू इत्यर्थः न अव्ययम् अग्रे पारणा श्लोकं द्रष्टुमिच्छति वा अस्तु महोदय भवतः न अव्ययं पारणा आकारान्त स्त्रीलिङ्ग पारणा शब्दः प्रथमा एकवचनम् अर्थः भोजनं स्यात् भोजनम् अस्ति इत्यर्थः ओके अस् धातुः oh my god लिङ्ग
विधिलिङ् हम्म। अस् धातोः विधिलिङ् महोदय सत्यं प्रथम सत्यं। एकवचनं हाँ, भवत् भवत् भव भव भवति भवति भोजनं भवति भवति वा? विधिलिङ् इत्यस्य भवेत् भवेत् भवेत्। हाँ, भवेत् भवेत् हाँ। स्यात् अन्यानि रूपाणि कानि विधिलिङ् रूपाणि अस् धातोः? स्यात् स्यातां स्युः स्यात् स्यातां स्युः मध्यमपुरुषे न जानामि ओ मै गाड् अस्माकम् एन्सैक्लोपीडिया हर्षमहोदय किं भवति? अस्तु, एकवारं पुनः समीक्षणं कुर्मः। स्यात् स्यातां स्युः स्याः स्यातं स्यातं स्यात् स्यात स्याम स्यां स्याव स्याम। अस्तु। अस्मरणे मम अहं महिषी अस्मि सर्वे सर्वे ता विहता। पुनरेकवारं श्लोकं अत्र न दृश्यते वा पदम्? ओ ओ ओ य ओ अस्तु विहता विहता आकारान्त स्त्रीलिङ्ग विहता शब्दः विना इत्यर्थः सत्यं सत्यं। पीडिता व्यथिता क्षता नष्टा एतदपि वक्तुं शक्नुमः। विना सत्यं विना इति अर्थः। अत्र हन् धातोः त त प्रत्ययरूपं वि इति उपसर्गम्। So Vina is like an extension of the meaning. So I should just सत्यं। तव okay. तव युष्मद् सप्तस्य षष्ठी विभक्ति प्रथमपुरुष अयो षष्ठी विभक्ति एकवचनम्। अत्र कस्य विषये अस्ति? दशसिंहस्य विषये सिंहस्य विषये सत्यं। दकारान्त पुल्लिङ्ग युष्मद् षष्ठी एकवचनम्। एवम् अव्ययम् and then एवं तत् कार्यमपि इत्यर्थः तत्र सत्यं। सन्दर्भानुसारेण तत् कार्यं साम्यं सदृश्यं यथा एतदपि वक्तुं शक्नुमः। भवेत् भवेत् भूधातुः विधिलिङ् प्रथमपुरुष एकवचनं राजश्री महोदय भवत्येव भवेत् भवेत् स्यात् स्यातां स्युः सो भवेत् भवेतां भवेयुः भवेः भवेतं भवेतं भवेत भवेम भवेव भवेव भवेम भवेम इति उत्तमपुरुष एकवचनं भवेम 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 नो भवेम भवेम भवेव भवेम। अस्तु अत्र कर्तरि कर्मणि वा परस्मैयात्मनेपदी वा इत्यपि वक्तव्यम्। ओ अस्तु महोदय ओके अलुप्तः अलुप्तः अकारान्त पुल्लिङ्ग अलुप्त शब्दः
लुप् धातुः इत्यहं मन्ये तप्रत्ययः देन् तदपि परस्मैपदी न न परस्मै आत्मने क्रियापदानां विषये अत्र सो नामपदम् अलुप्तः तप्रत्ययः ओके अलुप्तः लुप् धातुः एनिवे वी डोंट नीड इट सो समासविषये न लुप्तः अलुप्तः अस्तु अलुप्त अप्रक्षितः अविहतः न लोपः अलोपः च अव्ययं मुनेः मुनेः मुनिशब्द इकारान्त मुनिशब्दः षष्ठी विभक्ति एकवचनं वसिष्ठस्य इत्यर्थः क्रियार्थः क्रियार्थः अकारान्त पुल्लिङ्ग क्रियार्थ शब्दः क्रियार्थशब्दः मीनिङ्ग् इस् अर्थः यागकारणार्थं याग इत्यादि कारणार्थं सत्यं क्रियार्थशब्दस्य प्रथम एकवचनं साधारण अर्थमस्ति किमपि कार्याय उपयुक्तवस्तु साधारणार्थः परन्तु अस्मिन् सन्दर्भे होमसाधनं यागसाधनम् इति अर्थः अस्ति क्रियार्थः इति उच्यते सो तत्र अस्तु अस्तु सर्वेभ्यः अवगतं वा एतावत्पर्यन्तम् अस्तु प्रश्नाः न सन्ति चेत् अग्रे गच्छामः धन्यवादः महोदय धन्यवादः महोदय सुधा महोदय समासकार्यं करोतु कृपया सायं स्वदेह स्वस्य देहः षष्ठी तत्पुरुष स्वदेहस्य अर्पणं अगेन षष्ठी तत्पुरुष स्वदेहार्पणं can this be स्वदेहार्पणस्य निष्क्रयं स्वदेहार्पण अत्र अर्थः कः सामान्य भाषया वदतु अर्थः कः स्वस्य देहम् अर्पितं कर्तुम् इच्छति अर्पितुं कर्तुम् इच्छति परन्तु अस्य निष्क्रयेण निष्क्रय तृतीया विभक्तिं त्यजतु स्वदेहार्पण निष्क्रयः इत्युक्ते किम् निष्क्रयः इत्युक्ते किम् क्रेतुं मूल्यं प्रैस् स्वदेहार्पण मूल्यं तस्य अर्थः कः स्वदेहार्पणम् एव निष्क्रयः अत्र मूल्यं किमस्ति सः दिलीपः किं मूल्यं दातुमिच्छति स्वस्य देहमेव मूल्यरूपेण दातुम् इच्छति अतः स्वदेहार्पणम् एव निष्क्रयः कीदृशः समासः अवधारणापूर्वपद कर्मधारय सत्यम् उत्तमं स्वस्य देहः स्वदेहः स्वदेहस्य अर्पणं स्वदेहार्पणं द्वे अपि षष्ठी तत्पुरुष समासौ स्वदेहार्पणम् एव निष्क्रयः his self body the sacrifice of his own body itself is the price that he is willing to pay
अतः अवधारणा पूर्वपद कर्मधारय उत्तमम्। अनन्तरं किं महोदय कर्तव्यम्? महोदय क्षम्यतां सो निष्क्रयः अपि समासपदमेव अस्ति सत्यं सत्यं। तदपि वक्तुं कथं? निष्क्रयः समासः अस्ति वा सन्धि अस्ति वा तत्र? नि नि प्लस् क्रिया निष्क्रिया। निस् निस् निः नि निस् निस् क्रिया निष्क्रिया तत्र समासः अस्ति वा सन्धि अस्ति वा? प्रायः केवलं प्रादिसमास निस् इस् प्रादि निर्गतः क्रयः यस्मात् सह वा प्रादिबहुव्रीहि समासः अपि अस्ति सन्धि अपि अस्ति निष्क्रिया निष्क्री निष्क्रि व्युत्पत्तिः कथं कुत्र अस्ति? निष्क्रियते इति विनीयते निष्क्रियते इति निष्क्रियः प्रायः समासः नास्ति अत्र। ओके निष्क्रियते इति निष्क्रियः निष्क्रयः। अस्तु। सो नी उपसर्ग नास्ति वा तत्र? नी उपसर्ग एव अस्ति तत्र। अस्तु सुधा महोदय, अत्र किं कर्तव्यम् अग्रे? स्वदेहार्पणमेव निष्क्रयः स्वदेहार्पणनिष्क्रयः इति रूपम् आगच्छति। तदनन्तरं किं कर्तव्यम्? तेन तेन इति योजितव्यम्। अस्तु। अग्रे अलुप्तः। अलुप्तः अलुप्तः न लोपः न लुप्तः अलुप्तः कीदृशः समासः? नै तत्पुरुष नै but तत्पुरुष। I'm just wondering if it is aluptah nehe kriyaर्थः aluptah. Could it be aluptah simhah? Are we not talking about aluptah simhah? If it is so, then न इतर अर्थं अविहतः क्रियार्थः यज्ञसाधनं तस्य न लोपः भवति। मम देहार्पण निष्क्रयेण मूल्येन वसिष्ठस्य यज्ञकार्यार्थं किमपि लोपः न आगच्छति। अवगतं वा? क्रियार्थः महोदय सन्देहः। सो क्रियार्थः अलुप्तः। ओके सो साधनम् इस् नाट् लास्ट्। सत्यं तेनोः विषये एक्चुअली सत्यं। क्रियार्थः या अर्थः पुनः क्रिया अर्थः क्रियार्थः can be क्रियार्थः कथं? कार्यार्थं क्रिया कार्यार्थः कार्यः अर्थः वा कथं? नो
कार्य अत्र एकवारं सामान्य अर्थं पश्यतु किमपि कार्याय उपयुक्तवस्तु उपयोगस्तु हाँ। कार्याय ओ कार्याय अयं क्रिया अर्थः यस्य सः बहुव्रीहि समासः अस्ति अत्र क्रिया अत्र क्रियायाः अर्थः न वा क्रियायाः क्रियार्थः अत्र मुनेः क्रियार्थः अलुप्तः न अलुप्तः भवेत् इति वाक्यमस्ति किल मुनेः एवं करणेन मुनेः क्रियार्थः अलुप्तः अत्र क्रियार्थः इति अलुप्तस्य विशेषणमस्ति होमसाधनं सो अत्र वयम् अर्थ इत्यस्य विषये न वदामः क्रियायाः विषये अपि न वदामः महोदय परन्तु क्रियायाः अर्थः इति क्रियायाः क्रिया इति स्त्रीलिङ्गशब्दं क्रियायाः अर्थः न महोदय अलुप्तः क्रियार्थः इत्युक्ते क्रियार्थः विशेष्यं भवति अलुप्तः विशेषणं भवति अलुप्तः क्रियार्थः अलुप्तः यज्ञसाधनं सत्यं सत्यं अलुप्तः विल् बि विशेषणम् अलुप्तः यज्ञसाधनम् अलुप्तः यज्ञसाधनं सत्यम् अलुप्तः इति विशेषणं भवति क्रियार्थः अत्र यज्ञसाधनम् इति तस्य अर्थः अस्ति किल so we are not talking about the kriya we are also not talking about the artha क्रियायाः अर्थः क्रियार्थः एवमपि अस्ति वा क्रियायाय अयं क्रियायै इयं चतुर्थी तत्पुरुष क्रियया इयं वा क्रियया अयं वा क्रियायै इयं क्रिया स्त्रीलिङ्गम् अस्ति किल क्रियायै अयं क्रियायै अयं किसी कार्य के लिए उपयोगी समथिंग दैट इज यूज्ड फॉर सम पर्पस so I feel Mahodaya, can't it be Chaturthi Tatpurusha? That is what she said, yeah. तदेव वयं पश्यामः किल अत्र हिंदी भाषात् किसी कार्य के लिए उपयोगी हर्ष महोदय या प्रशांत महोदय कथम अस्य अर्थं वक्तुं शक्नुमः Like he's using like his body to be used for selling or like using something. No, we are going somewhere else. We are not talking about the body. No, किसी कार्य के लिए means there is some work for which this was
useful. Used. Something else. This is being used for something else. एवं स्वीकुर्मः चेत् बहुव्रीहिः भवति. विग्रहवाक्ये एव मम सन्देहः. अस्तु, एवं कुर्मः. अग्रे गच्छामः. कक्षानन्तरं सम्भाषणं कुर्मः. एकमपि प्रश्नः महोदय. सो क्रियासाधनः धेनुं प्रति उक्तं तत्र. साधना एव न साधना. न धेनोः मोचनं तदनन्तरं मम देहं भवतः भोजनम्. एवं करणेन मुनेः यज्ञे लोपः नागच्छति. एवं. So the whole sequence, substituting the whole act of. Okay. समासस्य विषये कक्षायाः अन्ते चर्चिष्यामः. अग्रे करोतु सुधा महोदय. अत्र क्रियापदत्रयमस्ति. प्रथमे पादे रुक्मिणी महोदय कृपया म्यूट् मध्ये भवतु. प्रथमे पादे सुधा महोदय किमस्ति? त्वत् सिंहात् मोचनं कर्तुं एषा धेनुः अर्हा न्याय्या अर्हा अस्ति इति तत्र अध्याहृतं क्रियापदमस्ति. अत्र न पारणा स्यात् एकम् अन्यं क्रियापदं भवेत् अलुप्तः च मुनेः क्रियार्थः. अत्र भवेत् इति तृतीयं क्रियापदम् अस्ति. इदानीं प्रश्नान् पृच्छतु कृपया. अस्ति, का अस्ति, इयम् अस्ति, पुनः का अस्ति, सा इयम् अस्ति. देन् कीदृशी अस्ति, दट् इस् अर्हा. न्याय्या सा इयम् अस्ति. एकं चिन्तयतु. का अस्ति, न्याय्या अस्ति, अर्हा अस्ति. का अर्हा अस्ति, सा इयं धेनुः अर्हा अस्ति. एवं करणेन अर्थम् अवगमनं सुलभं भवेत्. हू इस् अर्हा? का अस्ति, न्याय्या अस्ति, पुनः का अस्ति, और कीदृशी का अस्ति, इयं सा अथवा द्विवारमपि कर्तुं शक्यते. सा इयम् अस्ति, सा इयं न्याय्या अस्ति. न्याय्या अस्ति. किं कर्तुं मोचयितुं. केन मोचयितुं? स्वदेहार्पणनिष्क्रयेण मोचयितुं. and then पुनः केन मया स्वदेहार्पणनिष्क्रयेण मोचयितुं. फ्रॉम whom? कस्मात् मोचयितुं? भवतः मोचयितुं. सत्यं.
किं कर्तुं न्याय्या अस्ति मोचयितुं कस्मात् मोचयितुं भवतः केन मोचयितुं मया कथं मोचयितुं स्वदेहार्पणनिष्क्रयेण अग्रे स्यात् स्यात् what is स्यात् का स्यात् और का स्यात् विहता going without पुनः का स्यात् न पारण न विहता न विहता न पारण स्यात् न विहता विहता and then का न पुनः का न विहता पारण so food तव तव कस्य न विहता पारणा न विहता तव का न स्यात् विहता न स्यात् पुनः का न स्यात् पारणा कस्य विहता तव कथं न स्यात् एवं भवेत् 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 क्रियार्थः भवेत् प्रश्नः कः भवेत् कः भवेत् क्रियार्थः भवेत् कः भवेत् क्रियार्थः अलुप्तः न भवेत् अलुप्तः क्रियार्थः न भवेत् then whose मुनेः so कस्य क्रियार्थः probably कः भवेत् क्रियार्थः भवेत् न अलुप्तः एव अलुप्तः after what might not happen the lopa might not happen again पुनः कः अलुप्तः भवेत् क्रियार्थः can I say that कीदृशः तत्र विशेषविशेषणभावः अस्ति किल कीदृशः क्रियार्थः भवेत् अत्रापि I think I should include एवं कथं अलुप्तः भवेत् एवं so evam applies to both evam means what this whole thing whatever is in the first pada अन्वयं करोतु न्याय्या सा इयं मया स्वदेहार्पणनिष्क्रयेण मोचयितुं भवतः मया स्वदेहार्पणनिष्क्रयेण मोचयितुं I started with न्याय्या सा इयं भवतः अस्तु भवती करोतु I started with न्याय्या सा इयं भवतः no I'll go with न्याय्या सा इयं न्याय्या अस्ति सो एव प्रश्नलेखनसमये if you go in the reverse you'll form the anvaya krama
स्वदेहार्पणनिष्ठयेन स्वदेहार्पणनिष्क्रियेण मया मया स्वदेह स्वदेहार्पणनिष्क्रियेण भवतः न्याय्यासाय्यं मोचयितुं भवतः मोचयितुं मया स्वदेहार्पणनिष्क्रियेण भवतः मोचयितुं सा इयं न्याय्या अस्ति. She is eligible. एवं द्वितीयं एवं तव पारणा न विहता तव पारणा न विहता स्यात्. And then च मुनेः क्रियार्थः अलुप्तः भवेत्. मया स्वदेहार्पणनिष्क्रियेण सा इयं भवतः मोचयितुं न्याय्या अस्ति. एवं तव पारणा विहता न स्यात्, मुनेः क्रियार्थः च अलुप्तः भवेत्. अस्तु, प्रश्नाः सन्ति वा? सर्वेभ्यः अवगतं वा? अग्रे क्षम्यतां महोदय, तद् व्याकरणांश इदं शब्द नट् तद् टैप् अस्ति. कुत्र व्याकरणश प्रथम भाग मकारान्त स्त्रीलिंग इदम् क्षम्यतां. धन्यवादः. अस्तु, अग्रे कुर्मः. पठतु हर्ष महोदय. अग्रे किं भवति? तथेति गामुक्तवते दिलीपः सद्यः प्रतिष्टम्भ विमुक्तबाहुः संन्यस्तशस्त्रो हरये स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य. एतत् पदं पुनः पठतु. प्रतिष्टम्भ विमुक्तबाहु. अत्र एकक्षणं द्विपदद्वयमस्ति. सद्यः प्रतिष्टम्भ विमुक्तबाहुः. एतत् पदं संन्यस्तशस्त्रो. संन्यस्तशस्त्रः, संन्यस्तशस्त्रो. अन्तिमं पदं स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य. स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य. सर्वं पठतु. तथेति गामुक्तवते दिलीपः सद्यः प्रतिष्टम्भ विमुक्तबाहुः संन्यस्तशस्त्रो हरये स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य. तथेति गामुक्तवते दिलीपः सद्यः प्रतिष्टम्भ विमुक्तबाहुः संन्यस्तशस्त्रो हरये स्वदेहमुपानयत् पिण्डमिव आमिषस्य. अत्र प्रतिष्टम्भ विमुक्तबाहुः
इत्युक्ते बाहो मुक्तवान् बाहोः विमुक्तिं प्राप्यते किमर्थम् एवं पदमस्ति कस्य विषये अस्ति दिलीपस्य विषये किमर्थं किम् अभवत् तस्य बाहोः विषये बाहोः स्तब्धः अभवत् विमुक्तबाहुः इदानीं तस्य विमुक्तिम् आगच्छति प्रतिष्ठम्भ विमुक्तबाहुः यस्य बाहुः विमुक्तिः प्राप्यते दिलीपः तादृशः दिलीपः सद्यः इत्युक्ते अद्य देन् तस्मिन् क्षणे एव अत्र गाम् उक्तवते गाम् अत्र पदद्वयमस्ति यस्य अर्थः किञ्चित् भिन्नमस्ति गाम् साधारणतया गाम् इत्युक्ते किम् गौः विषये गो प्रातिपदिकस्य गो शब्दस्य द्वितीया एकवचनं रूपमस्ति अत्र गाम् इति वाक्यम् इति अन्यः अर्थः अपि अस्ति तस्य गाम् इत्युक्ते वाक्यं यत्किमपि उक्तं केनापि सन् न्यस्त न्यस्त इत्युक्ते न जानामि महोदय कोऽपि जानाति वा न्यस्त कीप् आपोसिट् त्यक्त त्यक्तशस्त्रः सो कीदृशः दिलीपः अस्ति यस्य बाहोः विमुक्तिः आगच्छति अथवा अनन्तरं सः शस्त्रं त्यक्तवान् तादृशः दिलीपः किं कृतवान् हरये अत्रापि किञ्चित् भिन्नम् अस्ति साधारणतया हरये इत्युक्ते विष्णुविषये विष्णोः विषये परन्तु हरि इत्यस्य अन्यः अर्थः अपि अस्ति सिंहः हरि इत्युक्ते सिंहः अस्मिन् सन्दर्भे सिंहाय सिंहाय किं कृतवान् दिलीपः स्वदेहम् उपानयत् ऑफरिंग समर्पितवान् पिण्डम् इव शरीरं तथा इति अत्र गाम् इत्युक्ते वाक्यम् इति मया उक्तं किल कीदृशं वाक्यम् अथवा किं वाक्यं तथा इति इत्युक्ते तथास्तु इति स्वीकरोतु पूर्वस्मिन् श्लोके किं अभवत् दिलीपः उक्तवान् मम शरीरमेव स्वीकरोतु नन्दिन्याः स्थले तदा सिंहः किं वदति तथास्तु इति वाक्यम् उक्तवान् एतत् श्रुत्वा विमुक्तबाहुः दिलीपः त्यक्तशस्त्रः विमुक्तबाहुः दिलीपः झटिति तस्मिन् समये सिंहाय स्वदेहं समर्पितवान् इति श्लोकस्य सामान्यर्थः अवगतम् यदा सिंहं तथास्तु इति वाक्यम् उक्तवान् यत्र सिंहः भवेत् क्षम्यतां सिंहः
तदा दिलीपः बन्धविमुक्तः अभवत्। सः शस्त्रं विसृज्य सिंहाय स्वस्य देहं समर्पितवान्। अवगतम्? अवगतम्। सर्वेभ्यः अवगतं वा? महोदय, सन् इति शत्रुप्रत्ययः अस्ति। अग्रे पश्यामः। एकमेकं लेट्स् गो स्टेप् बै स्टेप्। ओके, पदविच्छेदं करोतु महोदय। तथा इति गाम् उक्तवते दिलीपः सद्यः प्रतिष्ठं विमुक्तबाहुः। समासपदम् अस्ति, प्रतिष्ठम्भ विमुक्तबाहुः। सः न्यस्तशस्त्रः सन् न्यस्तशस्त्रः। तत्र सन्धि नास्ति। सः क्षम्यतां सः एव मम दोषः। ओके। शस्त्रः हरये स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य। सत्यं। तथा इति गाम् उक्तवते दिलीपः सद्यः प्रतिष्ठम्भ विमुक्तबाहुः। सः न्यस्तशस्त्रः हरये स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य। सन्धि कुत्र सन्धिः अस्ति? तथा इति गुणसन्धि। इति गाम् उक्तवते गुणिताक्षर। दिलीप सद्य प्रतिष्ठं विमुक्तबाहु। सः न्यस्तशस्त्रः। तत्र विसर्गस्य लोपः भवति। तदनन्तरं न्यूडागमसन्धि नकार आगच्छति। यमुनागमसन्धि। and after that न्यस्तशस्त्रः तत्र विसर्गस्य उक्तं तदनन्तरं गुणसन्धि। हरये स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य। तत्र सवर्णदीर्घसन्धि। सत्यं। तथा इति गुणसन्धि। दिलीपः सद्यः अत्र विसर्गस्य सकारादेशः अस्ति। वक्तुं समये लेखनसमयेन दिलीप सद्य प्रतिष्ठम्भ विमुक्तबाहुः इति वक्तव्यम्। अत्र यमुडागमसन्धि नकारस्य आगमनम् आगच्छति। सत्यं, मया न लिखितं, लेखिष्यामि। अत्र विसर्गस्य उत्वम् आगच्छति। इव आमिषस्य सवर्णदीर्घसन्धि। अग्रे तथा अव्ययम् इति अपि अव्ययम्। गाम अत्र तथा पदस्य तेन प्रकारेण इति अर्थः। इति एव, परन्तु अत्र तथा इति एकं पदम् इव स्वीकर्तव्यम्। एवमस्तु इति सिंहः उक्तवान्। तथास्तु इत्यपि वक्तुं शक्नुमः। गाम् ओकारान्त गो शब्दः गाम्
इत्युक्ते इन्द्रिय अपि गो अपि वाणी अपि अस्ति। सत्यं सत्यम् अत्र द्वितीया एकवचनं गोशब्दस्य भिन्नम् अर्थमस्ति वाणीं वचनम् अस्ति धेनुम् इति न अत्र वाणीम् अथवा वचनम् वचनम् उक्तवते is कीदृशं पदम् it's not it's not tavatu, right, Mahadev? उक्तवान् न Yeah, अर्थम् उक्तवान् but कीदृशं so पदम् इति वच् धातुः सत्यं वच् धातोः उक्तवतु एव उक्तवत् उक्तवते चतुर्थी एकवचनरूपम् दर्शयामि वच् धातोः तवतु रूपम् उक्तवत् उक्तवत् इति आगच्छति उक्तवता उक्तवते उक्तवतः उक्तवतः उक्तवती इति चतुर्थी एकवचनम् धन्यवादः कथितवते दिलीपः अकारान्त पुल्लिंग दिलीप शब्द प्रथमा विभक्ति एकवचनम् राजा सद्यः अव्ययम् और सत्यं तत्क्षणे तत्क्षणे तस्मिन् क्षणे तत्क्षणं सपदि इत्यपि अन्यः पर्यायपदमस्ति प्रतिष्ठम्भ विमुक्त बाहुः इस उकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम् प्रतिष्ठम्भ मीन्स प्रतिष्ठा स्तंभ इत्युक्ते स्तंभ इज हेड लाइक स्थगित प्रतिष्ठम्भ स्थगित तस्य बाहुः स्थगितम् अभवत् किल स्थगित विमुक्त बाहुः यस्य बाहुः पूर्वं स्थगितम् अभवत् इदानीं विमुक्तः अस्ति प्रतिष्ठम्भ इत्युक्ते प्रतिबन्धः स्तम्भः विमुक्तः विमुक्त मुच् धातोः त प्रत्ययं मुक्त निर्मुक्त बन्धनात् रहित बन्धनरहित इति अर्थः समस्तपदस्य अर्थः अस्ति प्रतिबन्धनात् रहितः प्रतिबन्धमुक्तः स्तम्भं भुजं पुनः चालयितुं शक्तः स्तब्धं क्षम्यताम् अवगतम् सर्वेभ्यः अवगतं वा प्रश्नः अस्ति वा महोदय स्तब्धम् स्तब्धम् आं महोदय अंडर्स्टूड अस्तु अग्रे सः अस्तु न्यस्तशस्त्रः महोदय उक्तवते किमर्थं चतुर्थी उक्तवते हरये for the simha who uttered tathastu simhaya uktavate simhaya so that simha who had uttered tathastu for him Dileepa went to sacrifice his body eva
Okay, okay, अवगतम्? okay. Mm-mm. न्यस्तशस्त्रः न्यस्तशस्त्रः अकारान्त नपुंसकलिङ्गं नो अत्र दिलीपस्य विषये सो मे बि पुल्लिङ्गं सत्यं पुल्लिङ्गं शस्त्रम् इति नपुंसकलिङ्गम् अस्ति so that should tell you what type of pada samasa there it is. yeah it's a Bauri. Okay, so न्यस्त शस्त्र अकारान्त पुल्लिङ्ग न्यस्त शस्त्र शब्दः प्रथमा विभक्ति एकवचनम् अर्थः कः? त्यक्त्वा त्यक्तशस्त्रं दिलीपः त्यक्तशस्त्रदिलीपः त्यक्तायुधः एवमपि वक्तुं शक्नुमः. निहितायुधः त्यक्तायुधः विसृष्टायुधः. अत्र न्यस्ता इत्यत्र अस्-धातोः त प्रत्ययं रूपमस्ति नि उपसर्गस्य योजनेन. निहित स्थापित निसृष्ट इत्यर्थः. सो त्यागं कृतवान् त्यक्त. Okay, so Kshamita Mahoday, so we have to write this Sandhi? No. I only right? For your understanding, our understanding. Okay, so we don't have to write this Sandhi. No. Only this part we have to write. Okay. Generally providing more information only for understanding. Understanding. Haraye. Haraye. इकारांत पुल्लिंग हरि शब्द चतुर्थी विभक्ति एक वचनम हरये सिंहाय स्वदेहम स्वदेह अकारांत पुल्लिंग स्वदेह शब्द द्वितीय विभक्ति एक वचनम अर्थः मम शरीरम स्वकायम आत्मनः शरीरं स्वशरीरम् उपानयत् नी धातु उपसर्ग आत्मनेपदी लंग लकार प्रथमा विभक्ति नो प्रथमा पुरुष एक वचन आत्मनेपदी वा कर्तरी प्रयोगे लङ्लकारः प्रथमा पुरुष एकवचनं परस्मैपदं समर्पितवान् इत्यर्थः. पिण्डम् अस्ति किल नयति अथवा अतः परस्मै. पिण्डम् अकारान्त पुल्लिंग पिंड शब्द द्वितीय विभक्ति एक वचनम शरीरम कायम कायम पुल्लिंगे अपि अस्ति नपुंसकलिंगे अपि अस्ति. इव आमिषस्य अत्र कवलं सो ग्रास सो सत्यं शरीरम् इति अर्थः सत्यम्. अत्र कवलं किमित्युक्ते अग्रे आमिषस्य पदं दृष्ट्वा अहं वक्ष्यामि. इव सादृशम् आमिषस्य. सो आमिषः इस् पुल्लिंग पदम षष्ठी विभक्ति एक वचनम आमिष मीन्स मांस. सत्यं नपुंसकलिंगं षष्ठी एकवचनं मांसस्य कवलं. सो लैक ए lump of मांसं
So as soon as Simha said Tathastu, what Dilipa did was he left his, he became free from the Shapam or from whatever the Simha did to him to paralyze his arms. So he became free and then he left his Ayudha and then immediately he offered his Sharira like a lump of flesh. Atra kavalam we saw, right? Kavalaihi trunaihi. आस्वाद्भिः Mouthful aswadavadbhi kavalaihi trunaihi. So easy to eat. ग्रासैः Grasaha, तत्र satyam, grasaha. ग्रासं Grasa, satyam, satyam. प्रश्नाः सन्ति वा अत्र? अस्तु. अहम् एक श्लोके आमिषम् इति पठितवती. कुत्र कथं जानाति भवती? अहम् ऐ थिङ्क् व्यासविचार संथिङ्ग् अहं पठितवती. तत्र दीयते वसिष्ठः प्रति गामे गतवान् and सः अवदत् अहं ऐ थिङ्क् विश्वामित्र आरोपितवान् वसिष्ठ. तदनन्तरं वसिष्ठ प्रतिगामं गतवान् and watch if I am done this wrong, then I will be get a papam of eating amish like that. Yeah, कुत्रापि अहं पठितवती. अस्तु अस्तु. भवती स्मरति तत्तु उत्तमम् अस्ति. Yeah. So in the context, यद्या जनाः सुकर्मः आचरति तत् समये किमपि तस्य उपरि दोषाः आरोपति. So तत् समये means that samaya is pariksha samaya. So even Ram, Krishna, Vasishtha, they are not escaped from them. So who we are? Something like that. अत्र एकम् अन्यं दर्शयितुम् इच्छामि. कोशे अत्र पश्यन्तु आमिष इत्यस्य प्रयोगः दीयते उपानयत् पिण्डमिवामिषस्य. बहुत्र कोशे अस्ति रघुवंशात् प्रयोगः. बहूनां पदानां प्रयोगः रघुवंशात् एव दर्शितमस्ति. So I think Kalidasa invented the usage of these padas and that became a standard. अस्तु. महोदय बांग्ला भाषायामपि आमिषः इत्युक्ते मांसम्. अस्तु. बांग्ला भाषायाम्. I think they are all derived from Sanskritam, right? Vocabulary. So heavily derived. अस्तु. इदानीं भवती करोतु रुक्मिणी महोदय. धन्यवादः हर्ष महोदय. धन्यवादः महोदय. प्रतिष्ठम्भ विमुक्तबाहुः. अहं महोदय. न राजश्री. प्रतिष्ठम्भ विमुक्त
प्रतिष्ठम्भात् विमुक्तः प्रतिष्ठम्भविमुक्तः प्रतिष्ठम्भविमुक्तः बाहुः यस्य सः। उत्तमम्। कीदृशः समासः? पञ्चमी समानाधिकरण बहुव्रीहि। न न न न न न प्रतिष्ठम्भात् विमुक्तः, तत्र कीदृशः समासः? प्रतिष्ठम्भात् विमुक्तः तत्र पञ्चमी तत्पुरुष। तदनन्तरं समानाधिकरण बहुव्रीहि षष्ट्यर्थ सत्यं समानाधिकरण। सत्यं। प्रतिष्ठम्भात् विमुक्तः, प्रतिष्ठम्भ विमुक्तः पञ्चमी तत्पुरुषः। प्रतिष्ठम्भ विमुक्तः बाहुः यस्य सः प्रतिष्ठम्भ विमुक्त बाहुः षष्ट्यर्थ समानाधिकरण बहुव्रीहि। अत्र पञ्चमी तत्पुरुष अस्ति, तत्र मुक्त इति अपि उत्तरपदं भवितुम् अर्हति। केवलं भय भीत इत्येव न, मुक्त इत्यपि उत्तरपदं भवितुम् अर्हति। न्यस्तशस्त्रः। न्यस्त इत्युक्ते त्यक्त। न्यस्तः शस्त्र इति नपुंसकलिङ्गं पदमस्ति। न्यस्तं शस्त्रं येन सह। कीदृशः समासः? द्वितीयार्थ समानाधिकरण बहुव्रीहि। स्वदेहं। स्वस्य देहं षष्ठी तत्पुरुष। स्वस्य देह देहः तं। अस्तु। उपानयत् इत्येव क्रियापदमस्ति अत्र। उपानयत् इत्युक्ते किम् अर्थः? समर्पितवान्। कः उपानयत्? दिलीपः उपानयत्। कीदृशः दिलीपः? प्रतिष्ठम्भ विमुक्त बाहुः दिलीपः। पुनः कीदृशः सः? पुनः कीदृशः? न्यस्तशस्त्रः। उपानयत् इत्युक्ते समर्पितवान्। कस्मै किं समर्पितवान्? स्वदेहं समर्पितवान्। कीदृशं देहं? पिण्डम् इव न, कीदृशं देहं? स्वदेहं समर्पितवान्। कस्मै समर्पितवान्? हरये समर्पितवान्। कीदृशाय हरये? उक्तवते हरये। कदा समर्पितवान्? सद्य समर्पितवान्। कीदृशं स्वदेहं? तत्र पिण्डम् इव कस्य? आमिषस्य पिण्डम्। आमिषस्य पिण्डं, मांसस्य पिण्डं। स्वदेहं पिण्डं कस्य? स्वदेहं समर्पितवान् आमिषस्य पिण्डम् इव स्वदेहं। कीदृशं स्वदेहं? आमिषस्य पिण्डम् इव इति वक्तुं शक्यते वा? शक्यते शक्यते। आमिषस्य पिण्डम् इव स्वदेहं। उक्तवते तथा इति। कस्मै समर्पितवान्? हरये। कीदृशाय हरये? उक्तवते हरये। किम् उक्तवते हरये? इति उक्तवते हरये। उत्तमम् उत्तमम्।
कः उपानयत् सः दिलीपः कीदृशः दिलीपः प्रतिष्ठम्भविमुक्तबाहुः पुनः कीदृशः दिलीपः न्यस्तशस्त्रः किम् उपानयत् स्वदेहं कस्मै हरये कीदृशाय हरये उक्तवते हरये किम् उक्तवते हरये गाम् इत्यपि अस्तु अस्तु गाम् किम् इति गाम् उक्तवते तथा इति कथम् अथवा किम् इव उपानयत् पिण्डमिव so how in what way did he offer his body like a pindam कस्य पिण्डं आमिषस्य कस्य पिण्डम् आमिषस्य पिण्डम् कथम् अन्ते कथा कदा उपानयत् सद्यः उपानयत् अस्तु अन्वयम् तथा प्रतिष्ठम्भविमुक्तः बाहुः अत्र तथा इति तथा इति अस्तु सः प्रतिष्ठम्भविमुक्तः बाहुः न्यस्तशस्त्रः दिलीपः हरये हरये इति विशेषमस्ति तथा इति गाम् उक्तवते हरये तथा इति गाम् उक्तवते हरये स्वदेहं पिण्डमिव आमिषस्य स्वदेहं आमिषस्य पिण्डम् इव स्वदेहं पिण्डमिव उपानयत् आमिषस्य पिण्डमिव आमिषस्य स्वदेहम् आमिषस्य पिण्डमिव उपानयत् उत्तमम् तथा इति गाम् उक्तवत् पठतु भवती एव पठतु तथा इति गाम् उक्तवते हरये प्रतिष्ठम्भविमुक्तबाहुः न्यस्तशस्त्रः सः दिलीपः सद्यः स्वदेहम् आमिषस्य पिण्डम् इव उपानयत् अवगतम् आम् सर्वेभ्यः अवगतं वा अत्र प्रश्नाः सन्देहाः सन्ति वा महोदय प्रतिष्ठम्भ तत्र सन्धि अस्ति did we discuss that I forget न सन्धि अस्ति वा अत्र स्तम्भ प्रति उपसर्ग तत्र समये stha that becomes shta there is a sandhi see prati adhikam stamba iti padam due to sandhi karyam there's a shtutva sandhi there's a prakarah bhavati there's I forget the exact thing there is a स्तम्भ सी भावे अस्तु दृष्ट्वा वदतु भवती दृष्ट्वा वदतु okay I'll put it in the अस्तु and then the kriya padam that the kriya मङ्गलश्लोकं करोतु तदनन्तरं चर्चां कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ओं श्रीगुरुभ्यो नमः हरिः ओम् धन्यवादः एकं विषयं वक्तुम् इच्छामि शनिवासरे अपि अहं पाठयितुम् इच्छामि आगन्तुं शक्नुवन्ति वा न वा हर्ष महोदय न
अस्ति। अन्ये आगन्तुं शक्नुवन्ति वा? राम महोदय, मम प्रयत्नः अस्ति नवरात्रि इत्यस्मात् पूर्वं अन्वयरचनां यदि वयं समापयामः चेत् वासरद्वयं वयं विरामं स्वीकुर्मः, तदनन्तरं नूतनविषयं आरम्भं कुर्मः इति मम चिन्तनम् अस्ति. I think recording is on.